सर्वो मां वायुवाहि समन्तात् त्वं वाङ्मयत्वं चिन्मयः त्वमानन्दमयत्वं ब्रह्ममयः त्वं सच्चिदानन्दादियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्व तिष्ठति सर्वं जगदिदं त्वयिदयमेषति सर्वं जगदिदं त्वयि प्रतीयते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्बलानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्रोतनित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्त नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं